कृपया प्रार्थनां करोतु। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। हरि ओम् नमः सर्वेभ्यः। तर्हि अस्माकं विषयः कारकमिति तं विषयम् अग्रे सारयामः। एकनिमिषं स्क्रीन् शेर् करिष्यामि। दृश्यते वा स्क्रीन्? आम्। अस्तु। तर्हि कारकम् एतावत्पर्यन्तं यत् पठितं तस्य विषये प्रश्नाः सन्ति वा? गतकक्षायां पञ्चमी विभक्तिविषये एतावत्पर्यन्तं वयं पठितवन्तः इति मम स्मरणम्। आम्। गृहात् बहिः तावत्पर्यन्तं। तर्हि अग्रे पठिष्यामः। JK महोदय एव आरम्भं करोतु कृपया। शनैः शनैः गच्छति इत्यत्र। शनैः शनैः गच्छति आलस्यात् आलस्येन वा विभाषा गुणे स्त्रियां गुणे हेतौ पञ्चमी वा स्यात् स्त्रीलिङ्गे तु पञ्चमी न भवति अत्र आलस्यमिति गुणवाचकः शब्दः शनैः गमने आलस्यं हेतुः अतः आलस्यात् पञ्चमी भवति पञ्चम्याः विकल्पेन विद्यानात् पञ्चम्याः अभावे हेतैः इति सूत्रेण तृतीया भवति अतः हेतुर्तृतीयायाः विकल्पेन गुणं प्रति अपवादभूता पञ्चमी इति ज्ञेयम्। तर्हि अत्र एतावत्पर्यन्तं किं दृष्ट्वा अग्रे सरेम। सूत्रमस्ति विभाषा गुणे स्त्रियाम् इति सूत्रं। द्वितीयोऽध्यायस्य सूत्रमस्ति एतत्। तर्हि यदि न वदन्ति चेत् कृपया म्यूट् कुर्वन्तु, प्रतिध्वनिः श्रूयते। धन्यवादः। विभाषा इत्युक्ते वयं जानीमः। अन्म्यूट् कृत्वा वदतु कृपया। सूत्रे कानि पदानि सन्ति अत्र? विभाषा गुणे अस्त्रियाम् इति खलु। अत्र अवग्रहचिह्नः किं सूचयति? पृथक् रूपेण वदामः चेत् गुणे अस्त्रियाम् विभक्तिं भूत्वा सन्धिं भूत्वा गुणे स्त्रियाम् इति अभवत्। तर्हि कानि पदानि सन्ति? कति पदानि सन्ति सूत्रे? विभाषा त्रीणि। उत्तमं। त्रीणि पदानि। कानि तानि? विभाषा गुणे अस्त्रियाम्। उत्तमम् उत्तमं। तर्हि विभाषा इत्यस्य कः अर्थः? न जानामि। विकल्पेन विकल्प अन्यतरस्यां विभाषा वा एते पदे एतानि पदानि विकल्पं सूचयन्ति। विभाषा इत्युक्ते अत्र विकल्पः अस्ति। अनन्तरं कानि पदानि? गुणे अस्त्रियाम्। तर्हि गुणे इत्यस्य कः अर्थः इति द्रक्ष्यामः। अस्त्रियाम् इत्यस्य अर्थः किम् इत्यपि द्रक्ष्यामः, अर्थं द्रक्ष्यामः। तर्हि अत्र उक्तमस्ति गुणे हेतौ, गुणे इत्युक्ते हेतौ इति अर्थमस्ति। पञ्चमी वा स्यात्। वा स्यात् इति अर्थः कस्मात् आगतः? विभाषा इत्यत्र। गुणे हेतौ, गुणे इति सप्तम्यन्तं पदं खलु। गुणः गुणे, हेतुः हेतौ, गुरुः गुरौ खलु। तर्हि गुणे इत्यस्य अर्थः हेतौ। पञ्चमी इति अनुवृत्तिः अस्ति। कस्माश्चित् पूर्वस्मात् सूत्रात् पञ्चमी इति अनुवृत्तिः। गुणे हेतौ, गुणे इत्युक्ते हेतौ, पञ्चमी वा स्यात् इति प्रथमः अर्थः इत्यस्य सूत्रस्य।
तदनन्तरं विभाषा अस्त्रियामपि विकल्पः अत्र स्थलद्वये भवितुम् अर्हति इति प्रसङ्गद्वये भवितुम् अर्हति इति सूत्रेण उक्तं। कुत्र कुत्र विभाषा गुणे एकः अर्थः, तथैव विभाषा अस्त्रियाम् इति द्वितीयः अर्थः। विभाषा इत्युक्ते विकल्पः, गुणे इत्यस्य अर्थः हेतौ। तर्हि हेतौ विभाषा, कस्य विभाषा पञ्चमी भवति वा न वा इत्यस्य विभाषा इति प्रथमार्थः। विकल्पः कुत्र भवति इति प्रथमः प्रश्नः खलु। अस्माकं विषये किमस्ति? पञ्चमी विभक्तिः। अतः एतत् सूत्रं तस्मिन् प्रकरणे एव अस्ति, अष्टाध्याय्यां। तर्हि पञ्चमी विभक्तेः विकल्पः कुत्र भवति? गुणे अथवा अस्त्रियाम् उत अस्त्रियाम् अथवा। गुणे इत्युक्ते हेतौ पञ्चमी वा स्यात्, स्त्रीलिङ्गे तु पञ्चमी न भवति इति उक्तं। किमर्थं न भवति? अस्त्रियाम् इति उक्तम्। अस्त्रियाम् एतादृशी विभाषा नास्ति इति अर्थः। तस्य कः अर्थः साक्षात् इति उदाहरणं दृष्ट्वा अग्रे स्पष्टं भवति। तर्हि सूत्रस्य साक्षात् अर्थः किं? गुणे हेतौ पञ्चमी विभक्तेः विभाषा अस्ति, एतादृशी विभाषा, एतादृशः विकल्पः स्त्रियां नास्ति, स्त्रीलिङ्गे नास्ति इत्येव अर्थः सूत्रस्य साक्षात्। उदाहरणं दृष्ट्वा परिशीलनं कुर्मः। उदाहरणमत्र एव अस्ति, शनैः शनैः गच्छति आलस्यात् आलस्येन वा इति अत्र विकल्पः दर्शितः खलु। आलस्यात् इति एकं रूपम्, आलस्येन इति द्वितीयं रूपं। तर्हि यदि इदानीमपि प्रतिध्वनिः श्रूयते, क्षम्यताम्। शनैः शनैः गच्छति आलस्यात्, तत्र न कोऽपि दोषः, समीचीनं। शनैः शनैः गच्छति आलस्येन, तत्रापि न दोषः इति अर्थः। तर्हि अत्र वाक्यस्य साक्षात् अर्थः स्पष्टः वा? आलस्यात् शनैः शनैः गच्छति इत्युक्ते किम्? आलस्येन इत्युक्ते स्वयमेव आलस्यः अस्ति इति कारणम्, आलस्यात् इति अन्यस्य कारणम् इति वा? तथा न, तथा सूक्ष्मभेदः किञ्चित् भवितुम् अर्हति, किन्तु अत्र तु केवलं विभाषा अस्ति, विकल्पः अस्ति। तस्मिन्नेव अर्थे वक्तुः विवक्षानुगुणं रूपद्वयं भवितुम् अर्हति इत्येव चिन्तयन्तु। कस्मिन् सूक्ष्मार्थे कुत्र वक्तुः का विवक्षा भवितुम् अर्हति अन्यः विषयः। अत्र प्रथमं यदि अहं वदामि शनैः शनैः आलस्येन गच्छति, कः अर्थः वाक्यस्य? साधारणतया कः अर्थः इत्येव प्रश्नः। आलस्य कारणात् शनैः शनैः गच्छति, शीघ्रं न गच्छति, त्वरया न गच्छति, शनैः शनैः गच्छति। उत्तमं। कः सः? कोऽपि जनः, कश्चन। उत्तमम्। अत्र उक्तं नास्ति। तर्हि शनैः शनैः गच्छति, किमर्थं? कस्मात् कारणात्? आलस्यमस्ति तस्य। आलस्यम् इत्युक्ते सर्वे जानन्ति? किं? लेजिनेस्, तावत् सत्यम्। तर्हि अत्र अग्रे पश्यामः। अत्र आलस्यम् इति गुणवाचकः शब्दः। कः अर्थः? आलस्यम् इति गुणवाचकः शब्दः। गुणवाचकः शब्दः इत्युक्ते किम्? आलस्यम् इति कस्यचित् गुणः अस्ति, द्रव्यं नास्ति। आलस्यम् इत्युक्ते किं? द्रव्यम् इत्युक्ते किं? साक्षात् किञ्चित् अस्ति, जनः द्रव्यम् अस्ति, मटीरियल् अस्ति। आलस्यम् इति क्वालिटी अस्ति, गुणः अस्ति इति भेदः। तस्य विषये बहु किञ्चित् वक्तव्यमस्ति, न्यायशास्त्रे भवति। न्यायशास्त्रे बहु विस्तारेण अत्र भवति, किन्तु अस्मिन् विषये एतदेव चिन्तयन्तु। आलस्यम् इति किमस्ति? गुणः अस्ति, क्वालिटी अस्ति इति तु स्पष्टं खलु। गुणवाचकः शब्दः इत्यस्य अर्थः स्पष्टः? आम् महोदय। अस्तु। तर्हि अत्र आलस्यम् इति गुणवाचकः शब्दः। किमर्थम् एतदुक्तम् इत्युक्ते सूत्रे किमस्ति? गुणः अस्ति चेत् एव एतादृशी विभाषा। तत्रापि किं? शनैः गमने आलस्यं हेतुः। हेतुः इत्युक्ते किं? कारणम्। हेतुः इत्युक्ते कारणम्। किमर्थम् अत्र कारणं? शनैः गमने किं कारणमस्ति? शनैः गमनस्य आलस्यम्।
शनैः गमनस्य कारणम् अर्थात् हेतुः आलस्यम्। सः शब्दः गुणवाचकः इति स्पष्टम् एतावत्पर्यन्तम्। तर्हि आम् एतत् सूत्रं किं वदति? अतः आलस्यात् पञ्चमी भवति। सूत्रं किं वदति? गुणे विभाषा पञ्चमी भवति। गुणे पञ्चमी भवति। अत्र हेतु इत्यपि उक्तमस्ति। किं? सः गुणः हेतुः भवति अत्र। तस्यां दशायां पञ्चमी भवतु। तर्हि आलस्यात् कश्चन शनैः शनैः गच्छति इति वदामः चेत् न तत्र दोषः। सामान्यतया एतादृशं प्रयोगः भवति एव अस्माभिः। कश्चन जनः आलस्यात् शनैः शनैः गच्छति, नो चेत् तस्य एतदेव उदाहरणम्, अत्रैव समीचीनमेव उदाहरणं। स्पष्टं वा एतावत्पर्यन्तम्? आम् महोदय। आम् महोदय। अग्रे किं भवति? पञ्चम तर्हि अत्र विभाषा इति उक्तं खलु। कस्य विभाषा इत्युक्ते पूर्वम् अस्माभिः एतत् सूत्रं पठितमस्ति। यदा वयं तृतीयाविभक्तिविषये पठितवन्तः तदा हेतौ इति सूत्रं तदा एव अस्माभिः दृष्टमस्ति। हेतौ तृतीया भवति। यदि 2323 इति सूत्रं खलु, तस्मात् परम् एतत् सूत्रं पञ्चविंशः अतः एतत् सूत्रं। तर्हि यदि एतस्य सूत्रस्य प्रसक्तिः नास्ति वक्तुः इच्छानुगुणं, तर्हि विकल्पेन पञ्चमी भवतु इति अर्थः। पञ्चम्याः विकल्पेन विधानात्, पञ्चम्याः अभावे हेतौ इति सूत्रेण तृतीया भवति। अस्य सूत्रस्य किम् अर्थः? अतः हेतु तृतीयायाः अनेन सूत्रेण किं भवति? हेतौ इत्यनेन आलस्येन इति भवति। हेतौ इति सूत्रेण किं भवति? तृतीया भवति। हेतु तृतीया भवति। तत्र हेतु तृतीयायाः विकल्पेन गुणं प्रति अपवादभूता पञ्चमी इति ज्ञेयम्। तर्हि एतत् सूत्रं विकल्पं सूचयति अपवादरूपेण। तावदेव विषयः। स्पष्टम् एतावत्पर्यन्तं? तर्हि सामान्यतया अस्माकं किम् अत्र अवगमनं भवति? हेतौ इति सूत्रेण यत्र कश्चन गुणः कारणमस्ति तत्र तस्य तृतीया भवति। आलस्येन शनैः शनैः गच्छति, नो चेत् विकल्पेन पञ्चमी अपि भवितुम् अर्हति। अयमेव विषयः। स्पष्टम्? तर्हि अत्र अस्त्रियाम् इत्युक्ते किं द्रक्ष्यामः अग्रे, आगच्छति तदपि विषयः। जे.के. महोदय एव पठतु अग्रे। दण्डात् घटः इति प्रयोगः चिन्त्यः एव। यद्यपि घटस्य दण्डः हेतुः, तथापि गुणवाचकादेव पञ्चमी भवति इत्युक्तत्वा पञ्चमी न। दण्डस्तु न गुणः, अतः दण्डेन घटः इत्येव प्रयोगः। प्रज्ञायाः मुक्तिः इत्यपि न भवति। यद्यपि प्रज्ञा गुणः मुक्ते हेतुश्च, तथापि स्त्रीलिङ्गे न भवति इति निषेधात् पञ्चमी न भवति प्रज्ञायाः स्त्रीत्वात्। उत्तमं, बहु उत्तमं पठनं भवतः। तर्हि अत्र किम् अस्ति? दण्डाद् घटः इति प्रयोगः चिन्त्यः एव। चिन्त्यः इत्युक्ते किम्? अस्माभिः तस्य विषये चिन्तनं भवतु। अस्माभिः तत्र चिन्तनीयमस्ति। दण्डाद् घटः इति प्रयोगः भवितुम् अर्हति वा न वा इति अस्माकं चिन्तनं भवतु इति अस्य वाक्यस्य अर्थः। किमर्थम्? एतत् सूत्रं किं वदति? पञ्चमी भवतु विकल्पेन। तर्हि अत्र प्रसङ्गः कः अस्ति? घटः अस्ति। तर्हि अस्माकं यदि कुलालः घटस्य निर्माणं करोति भारतदेशे, कथं करोति? तत्र किञ्चित् चक्रमस्ति अधोभागे, तस्य उपरि मृत्तिकां स्थापयित्वा दण्डेन चक्रस्य वर्तनं कृत्वा, चक्रस्य परिचालनं कृत्वा, तत्र तेनैव दण्डेन सह किञ्चित् स्पर्शेन मृत्तिकातः दण्डस्य निर्माणं करोति इति सर्वे वयं जानीमः खलु। तर्हि अत्र दण्डः हेतुः अस्ति वा न वा इति प्रश्नः। हेतुः इत्युक्ते कारणं।
यदि घटस्य निर्माणं भवति तत्र कानि कारणानि? चक्रं भवतु, दण्डः भवतु, मृत्तिका अपि भवतु, एतत् सर्वम् अस्ति चेदेव दण्डस्य निर्माणं भवितुमर्हति। कुलालः अपि भवतु तत्र, एतत् स्पष्टं? तर्हि अत्र प्रश्नः उदेति, दण्डः हेतुः अस्ति वा न वा? किं चिन्तयन्ति भवन्तः? इन्स्ट्रूमेण्ट् अस्ति। हेतुः इत्युक्ते कारणं। मुख्य हेतुः नास्ति। तर्हि सामान्यतया हेतुः अस्ति इति वक्तुं शक्नुमः। मुख्य आमाम्। अस्ति वा न वा इति अन्यः प्रश्नः। दण्डस्य घटस्य निर्माणं भवति, तस्य एकं कारणं दण्डः अपि अस्ति इत्येव आम्। आशयः। अत्र किमुक्तं, यद्यपि घटस्य दण्डः हेतुः, तथापि गुणवाचकादेव पञ्चमी भवति इत्युक्त्वात् पञ्चमी न। सूत्रं किं वदति? गुणवाचकः शब्दः अस्ति चेदेव विकल्पेन पञ्चमी। यद्यपि घटस्य दण्डः हेतुः, दण्डः गुणवाचकः अस्ति वा? द्रव्यं। द्रव्यम् अस्ति। गुणवाचकः इत्युक्ते क्वालिटि। यथा आलस्यम् इति क्वालिटि अस्ति, तथा दण्डः इति साक्षात् द्रव्यम् अस्ति, मटीरियल् अस्ति, गुणः नास्ति। तदेव अत्र उक्तमस्ति। यद्यपि घटस्य दण्डः हेतुः, तथापि गुणवाचकादेव पञ्चमी भवति इत्युक्त्वात्। अस्य वाक्यस्य अर्थः स्पष्टः? पञ्चमी न इत्यस्मात् कारणात्। अत्रापि पञ्चमी विभक्तेः प्रयोगः अस्ति साक्षात् वाक्ये एव। एतत् स्पष्टम्? इत्युक्त्वात् इत्युक्ते किं? केन उक्तं गुणवाचकादेव पञ्चमी भवतु इति? साक्षात् अनेन सूत्रेण एव खलु। सूत्रे किं वदति? गुणे एव विभाषा। तर्हि यद्यपि घटस्य दण्डः हेतुः, तथापि पञ्चमी न भवति इत्येव विषयः। किमर्थं? दण्डः तु न गुणः, दण्डः द्रव्यं, दण्डः गुणः नास्ति। दण्डस्तु इत्युक्ते दण्डः तु न गुणः। अतः दण्डेन घटः इत्येव प्रयोगः। केन सूत्रेण? हेतौ इत्यनेन सूत्रेण। समीचीनः प्रयोगः कः अत्र? दण्डेन घटः इत्येव प्रयोगः, न तु दण्डाद् घटः। किमर्थं? दण्डः यद्यपि गुणः, क्षम्यतां, दण्डः यद्यपि हेतुः, गुणः नास्ति। स्पष्टम्? I think we use a little bit more terminology, but hopefully not too confusing. हेतुः, गुणः, सामान्यतया तस्य अर्थः सुलभतया एव अवगन्तुं शक्नुमः खलु। प्रश्नः अस्ति वा तस्य विषये? युबि महोदय किं चिन्तयति? अवगतं महोदय, स्पष्ट भवति। सर्वेषां कृते के आगतवन्तः अनन्तरं? मटीरियल् अस्ति, क्वालिटि नाट्। हा, तावदेव। अन्ये के आगतवन्तः? महोदय, एकः प्रश्नः अस्ति। गुणः अस्ति चेत् स्त्रियाम् अस्त्रियाम् इत्युक्ते गुणः अस्ति चेदपि स्त्रियां पञ्चमी विभक्ति न भवतु इति सूत्रं वदति वा? सत्यं, तस्यैव उदाहरणम् अग्रे दत्तमस्ति साक्षात्। उत्तमः प्रश्नः, तदेव द्रक्ष्यामः। अग्रिमे वाक्ये एव साक्षात् किम् उक्तमस्ति अत्र? प्रज्ञायाः मुक्तिः इत्यपि न भवति। अत्र कः प्रसङ्गः? मुक्तिः इत्युक्ते लिबरेशन् आङ्ग्लभाषायां मोक्षः। उत्तमं। प्रज्ञा इत्युक्ते ज्ञानं, प्रकर्षेण ज्ञानं। प्रज्ञा इत्युक्ते समीचीना बुद्धिः, न तु केवलं समीचीना, स्थिरा अपि बुद्धिः, प्रज्ञा। तर्हि मुक्तिः, मोक्षः कदा भवति, केन कारणेन भवति? वयं प्रायः इतस्ततः सामान्यतया जानीमः खलु। मुक्तेः कारणं ज्ञानं। ज्ञानमस्ति चेदेव मोक्षः भवितुम् अर्हति, एतत्तु वयं सर्वे जानीमः। तर्हि प्रज्ञा ज्ञानं, मुक्तिः मोक्षः। प्रज्ञा इति पदं कीदृशं? स्त्रीलिङ्गः अस्ति वा पुल्लिङ्गः शब्दः? आकारान्त स्त्रीलिङ्गपदः। हा, तर्हि अत्र मुक्तेः कारणं, मुक्तेः हेतुः कः इति पृच्छामः चेत् उत्तरं किं भवति? प्रज्ञा खलु। मुक्तेः हेतुः कः? प्रज्ञा इति स्पष्टं। प्रज्ञया। अनन्तरं प्रश्नः अस्ति,
तृतीया मुक्तेः हेतुः प्रज्ञा, सा प्रज्ञा गुणः अस्ति वा न? प्रज्ञा गुणः अस्ति वा न? किं गुणः चिन्तयन्ति? गुणः सर्वे चिन्तयन्ति गुणः इत्येव, साक्षात् द्रव्यं नास्ति, यथा दण्डः अस्ति तथा नास्ति। प्रज्ञा इति क्वालिटी अस्ति कस्यचित्। तर्हि प्रज्ञा अत्र हेतुः अपि अस्ति, गुणः अपि अस्ति। तर्हि अनेन सूत्रेण विकल्पेन प्रज्ञायाः मुक्तिः इति भवितुम् अर्हति वा न वा इति प्रश्नः। न भवति महोदय। किमर्थं? स्त्रीलिङ्ग् अस्ति एव तावदेव, तदेव उत्तमं। यद्यपि प्रज्ञा गुणः, यद्यपि प्रज्ञा मुक्तेः हेतुः च, तथापि स्त्रीलिङ्गे न भवति अस्त्रियाम् इति निषेधात्। अनेन अ इत्यनेन किम् अभवत्? अत्र निषेधः अभवत्। इति निषेधात् अत्र पञ्चमी न भवति, प्रज्ञायाः स्त्रीत्वात्। स्त्रीत्वात् इत्युक्ते प्रज्ञाशब्दः स्त्रीलिङ्गः, स्त्रीत्वम् अस्ति प्रज्ञाशब्दस्य, तस्मात् कारणात् निषेधः भूत्वा प्रज्ञायाः मुक्तिः इति प्रयोगः दोषवान्। तर्हि समीचीनः प्रयोगः किम् अत्र? कः? प्रज्ञया मुक्तिः। केवलं तृतीया एव भवतु अत्र हेतौ इत्यनेन सूत्रेण। प्रज्ञा प्रज्ञया, लता लतया, प्रज्ञया मुक्तिः इत्येव भवतु, न तु प्रज्ञायाः मुक्तिः। स्पष्टम्? स्पष्टं चेत् अग्रे सरेम। अत्र युवि महोदय पठतु। पर्वतः वह्निमान्। पर्वतः वह्निमान् ध्रुमान्, नास्ति घटो अनलुब्धेः। अत्र ज्ञानस्य धूमः हेतुः, अतः धूमात् पञ्चमी। घटाभावस्य उपलब्धिः हेतुः, अतः अनुपलब्धेः पञ्चमी। ननु घूमः न गुणः, धूमः सॉरी, ननु धूमः न गुणः, अनुपलब्धिः यद्यपि गुणः, तथापि स्त्रीलिङ्गे वर्तते। अतो विभाषा गुणे अस्त्रियायाम् इति सूत्रेण धूमात् अनुपलब्धेः इति अन्योः कथं पञ्चमी? अगुणवाचकात् स्त्रीलिङ्गां च पञ्चम्याः निषेधात् इति चेत् अत्र इदं समाधानम् अकर्त्युणे पञ्चम्याः विभाषा गुणे अस्त्रियायाम् इति सूत्रक्रमः अष्टाध्याय्याम्। तत्र विभाषा गुणे अस्त्रियायाम् इति सूत्रं द्विधा विभज्यते। विभाषा इति एकं सूत्रं, गुणे स्त्रियाम् इति द्वितीयं सूत्रम्। विभाषा इत्यत्र अकर्त्युणे पञ्चमी इति सूत्रात् पञ्चमी इति अनुवर्तते। विभाषा पञ्चमी भवति इति विभाषा इति सूत्रस्य अर्थः। गुणे स्त्रियायाम् इति द्वितीयसूत्रे विभाषा इति पञ्चमी इति च अनुवर्तते पूर्वोक्त अर्थः। पूर्वोक्तं वाक्यद्वयम् अस्य सूत्रस्य उदाहरणम्। इत्थं सूत्रं विभज्य व्याख्यानात् शिष्टानां प्रयोगे सति क्वचित् अगुणादपि स्त्रीलिङ्गादपि पञ्चमी विकल्पेन भवति इति ज्ञेयम्। उत्तमं पठनम्। तर्हि अत्र विषयः क्लेशकरः नास्ति, सुलभ एव विषयः। तत्र विवरणं बहु विस्तारेण दत्तमस्ति। कः विषयः इत्युक्ते एतावत्पर्यन्तम् अस्माभिः किं ज्ञातम् इत्युक्ते गुणे विभाषा भवति, विकल्पेन पञ्चमी भवति, अस्त्रियां तु न भवति इति वयं जानीमः।
तस्य अत्र प्रत्युदाहरणमस्ति इत्युक्ते अत्र एकम् उदाहरणमस्ति पर्वतः वह्निमान् धूमात् इति क्लासिकल् एग्जाम्पल् अस्ति न्यायशास्त्रे प्रमाणशास्त्रे वैशेषिकशास्त्रे ये जनाः प्रायः संस्कृतं पठन्ति ते न्यायशास्त्रमपि पठन्ति गुरुकुले इत्यत्र तर्हि एतादृशम् उदाहरणं प्रायः तैः बहुवारं श्रुतम् अस्ति इति अत्र अभ्युपगतमस्ति यथा वेदान्तश्रवणे रज्जुसर्पस्य उदाहरणं जानन्ति वा सर्वे सर्वत्र आगच्छति तादृशम् उदाहरणम् आम् आम् महोदय तर्हि मोहात् रज्जुं दृष्ट्वा कश्चन जनः अयं सर्पः इति चिन्तयति इति सामान्य उदाहरणमस्ति वेदान्तं पठन्ति चेत् रज्जुः सर्पः इति श्रुण्वन्ति एव सर्वत्र तथैव न्यायशास्त्रे पर्वतः वह्निमान् धूमात् इति कश्चन दृष्टान्तः अस्ति इति दृष्टान्तः चिन्तयितुं शक्नुमः महोदय वह्निमान् अर्थः वदामि वह्निः इति जानन्ति वा अग्निः अग्निः फायर वह्निः अग्निः समाना एव समानार्थकशब्दः अग्निः फायर इति वह्निमान् इत्युक्ते किम् तत्र अग्निः भवति इति वह्निं धारयति सः पर्वतः वह्निः अस्ति कुत्र अस्ति पर्वते अस्ति तस्मात् कारणात् पर्वतः कीदृशः वह्निमान् पर्वतः मतु प्रत्ययः वा महोदय मतु प्रत्ययः सत्यं मतु प्रत्ययान्तः वह्निमान् पर्वत इत्युक्ते कः अर्थः यस्य वह्निः अस्ति सः वह्निमान् सत्यं यस्य वह्निः सः पर्वतः वह्निमान् पर्वतः स्पष्टार्थः वह्निमान् इत्यस्य युबि महोदय धूमात् महोदय इट इज वकार अकार गकार राइट नी नी नकार अस्ति महोदय अत्र not हकार इट इज नकार अत्र लिखामि एकवारं वह्नि तत्र प्रिण्टिङ्ग् अपि समीचीनं नास्ति खलु तस्मात् कारणात् आङ्ग्लम् अपि लेखितुं शक्नोति वह्निमान् एतत् कार कार हकार इकार न नकार इकार कार वकारात् अनन्तरम् अकारः महोदय प्रथम व अ उत्तमम् उत्तमं सत्यं वह्निमान् ओके नाउ गॉट इट वह्निमान् उच्चारणं नकारः एव प्रथमं भवति सत्यं वह्निमान् इति भवति वह्निमान् इति दोषः प्रायः तत्र क्लेशः अपि भवति यत्र कुत्र नकार आगच्छति प्रायः तस्य उच्चारणं पूर्वे भवति मकारस्य स्थाने अस्ति तस्य विषये नकारस्य अपि अस्ति वा आम् पञ्चवर्णानामपि नासिकानाम् उच्चारणमेव प्रथमं भवति अस्तु अहं मकारस्य विषये तु श्रुतवान् मकार नकार गकार झकार ब्रह्म just like धीमत् is धीमान् सः विषयः भिन्नः आमाम् अत्र उच्चारणविषये भवती वदति अत्र यद्यपि अत्र आनुपूर्व्यां हकारः नकारात् पूर्वम् आगच्छति उच्चारणसमये नकारस्य उच्चारणं हकारात् पूर्वं भवति इति विषयः वह्निमान् वह्निमान् भेदः खलु so na is before उच्चारणसमये उच्चारणसमये तत्र दोषः नास्ति इति भवत्याः अभिप्रायः it becomes difficult to read when you have na inserted into her सत्यं you can't see whether it is na ga what प्रिण्टिङ्ग् इति अन्य विषयः मुद्रणम् इति अन्य विषयः आनुपूर्वी अन्यः विषयः उच्चारणम् अन्यः विषयः वर्णानाम् उच्चारणं प्रथमं भवति the difficulty is you have hakar and then there is a vyanjan inserted in that hakar and you can barely read it. I can't read it. मुद्रणस्य एकः विषयः सत्यम् उच्चारणस्य अन्यः विषयः अत्र उच्चारणस्य that I got. Yes, I understand. उत्तमम् उत्तमम् I was just complaining. Sorry. सत्यं न अवगतं तत्र एतद् यत्र अहं लिखितवान् न स्पष्टम् अस्तु तर्हि एतत् स्पष्टं वह्निः इत्युक्ते अग्निः तर्हि वह्निमान् पर्वतः वह्निमान् इति विशेषणं विशेष्यः कः पर्वतः विशेष्यः विशेषणं वह्निमान् स्पष्टम्
तर्हि अत्र किमस्ति विषयः? धूमात्। धूम इत्युक्ते किं? घूम नास्ति, धूमः, धूमात्। Smoke. Smoke. तावदेव, उत्तमम्। धूमपानम। धूम्रपान वर्जित है। तस्य उदाहरणं संस्कृतकक्षायां प्रायः न भवति, किन्तु आमाम् अस्तु। प्रायः कालिफोर्निया राष्ट्रे अस्ति तत् पर्वतं। सत्यं। अस्तु, तर्हि एतत् स्पष्टं चेत् धूमात् वह्निमान् पर्वतः इति सामान्य उदाहरणमस्ति न्यायशास्त्रे। अहम् उक्तवान्। कः अर्थः इत्युक्ते धूम इति स्मोक् इति वयं जानीमः। पर्वतः वह्निमान् अस्ति वा न वा इति संशयः अस्ति चेत्, सन्देहः अस्ति चेत्, यदि पर्वते धूमः दृश्यते तर्हि अस्माकम् अनुमानं भवितुम् अर्हति अयं पर्वतः वह्निमान् इति विषयः। अत्र धूमः दृश्यते, धूमं दृष्ट्वा अयं पर्वतः वह्निमान् इति अनुमितिः भवितुम् अर्हति। अनुमितिः इति ज्ञानम्। अत्र अनुमानप्रमाणमस्ति। साक्षात् यद्यपि पर्वते वह्निः न दृश्यते तथापि धूमं दृष्ट्वा, धूमः अत्र हेतुः, तं धूमं दृष्ट्वा अयं पर्वतः वह्निमान् इति उदाहरणं तु बहु सुलभमस्ति, किन्तु अस्य विषये बहु विस्तारेण वक्तव्यमस्ति। तत्र बहु किञ्चित् अस्ति। अनुमानप्रमाणस्य विषये अयम् उदाहरणं यथा रज्जुसर्पः अस्ति। स्पष्टं? तर्हि अस्माकं विषये किमस्ति? अत्र धूमात् इति पञ्चमी अस्ति खलु। तस्मात् कारणात् एतद् उदाहरणं। धूमात् इति का विभक्तिः इत्यत्र पञ्चमी विभक्तिः। हेतुः न तु गुणः। तर्हि अत्र किं भवति? धूमात् इत्यस्य पञ्चमी अभवत्। तर्हि धूमः हेतुः तु अस्ति, कारणमस्ति। कस्य कारणं? वह्निमान् पर्वतः इत्यस्य ज्ञानस्य कारणम्। अत्र किञ्चित् सूक्ष्मविषयः अस्ति, कश्चित् एकवारं वदामि। पर्वते यः वह्निः तस्य कारणं धूमः नास्ति। स्पष्टं? पर्वते यः वह्निः, अग्निः अस्ति, तस्य कारणं धूमः अस्ति वा? नास्ति। किन्तु वह्निमान् पर्वतः इति अस्माकं यत् ज्ञानम् उत्पद्यते तस्य ज्ञानस्य कारणं किं? पर्वते दृश्यमानः धूमः इति कारणं। तर्हि ज्ञानस्य हेतुः, ज्ञानस्य कारणं धूमः। वह्निमान् पर्वतः इति ज्ञानं, तस्य ज्ञानस्य हेतुः धूमः इति विषयः। स्पष्टं वा? आङ्ग्लभाषायां where there is smoke, there is fire. सत्यं। Yep. यत्र यत्र धूमः तत्र तत्र वह्निः इति वदन्ति। यत्र यत्र धूमः तत्र तत्र वह्निः इति किं वदामः? व्याप्तिः वदति। व्याप्तिः इत्यपि कश्चन परिभाषा शब्दः अस्ति, न वदामि इदानीं, प्रायः क्लेशः भवेत्। किन्तु यथा भवान् उक्तवान्, वेर् देर् इस् स्मोक् देर् इस् फायर्, यत्र यत्र धूमः तत्र तत्र वह्निः। तस्य तत्र रसायनपरिशोधनालये धूमः भवति किल, तत्रापि वह्निः इति वक्तुं शक्नुमः वा? आम्, अन्यावह्निः। कीदृशी तत्र अन्यावह्निः इति चिन्तयितुं शक्नुमः। तर्हि अस्य उदाहरणस्य विषये चिन्ता मास्तु इदानीं। कुत्रचित् आम्, अन्यत् भवितुम् अर्हति। अस्माकं विषये किम् इत्युक्ते अत्र वह्निमान् पर्वतः इति ज्ञानं, तस्य ज्ञानस्य हेतुः धूमः। तर्हि धूमः हेतुः तु अस्ति, किन्तु धूमः गुणः अस्ति वा अत्र? नास्ति। स्पष्टं? सः एव विषयः। अत्र सूत्रे किम् उक्तमस्ति? हेतुः यदा गुणः अस्ति तदानीम् एव तस्य विकल्पेन पञ्चमी भवतु इति सूत्रे उक्तमस्ति। तर्हि अत्र अस्मिन् उदाहरणे धूमात् पञ्चमी दृश्यते, ननु धूमः न गुणः इति प्रश्नः। तर्हि किमर्थम् अत्र पञ्चमी? कथं पञ्चमी इति प्रश्नः धूमस्य विषये। द्वितीयम् उदाहरणम् अत्र अस्ति, नास्ति घटः अनुपलब्धेः। एतदपि न्यायशास्त्रस्य एव उदाहरणम्। अनुपलब्धिः इति किञ्चित्
प्रमा अस्ति तत्र अनुपलब्धिप्रमाणम् इति वक्तुं शक्नुमः. एब्सेन्स् इति वदति, something is not there. So we don't have to get into the details. अनुपलब्धि इत्युक्ते उपलब्धिः नास्ति, एब्सेन्स् अस्ति, तर्हि तत्र घटः नास्ति कथं वदामः? घटस्य अनुपलब्धिः अस्ति. भवन्तः चिन्तयितुं शक्नुवन्ति अत्र क्लेशकरः किम् अस्ति, यदि घटः नास्ति, घटस्य अनुपलब्धिः अस्ति चेत् घटः नास्ति इत्येव वदामः खलु. तर्हि तथा नास्ति. न्यायशास्त्रे प्रत्येकस्य विषयस्य बहु सूक्ष्मतया चिन्तनं न भवति. तत्र कदा वयं घटः नास्ति इति वक्तुं शक्नुमः, तत्र चिन्ता अस्ति, गभीरा चर्चा अस्ति. तत्र अनुपलब्धिः इति एकः हेतुः. तर्हि अनुपलब्धिः अस्ति, तस्मात् कारणात् घटः नास्ति इति वक्तुं शक्नुमः. तर्हि यथा धूमात् पर्वतः वह्निमान् ज्ञानं, तथैव घटः नास्ति इति ज्ञानम् अनुपलब्धिः अस्ति घटस्य, तस्मात् कारणात् इति वाक्यस्य अर्थः. अस्माकं विषयं किम्? अत्र अनुपलब्धेः इति पञ्चम्यन्तं पदम्. अनुपलब्धिः इति स्त्रीलिङ्गपदं. कथम् अत्र स्त्रीलिङ्गपदस्य पञ्चमी विभक्तिः जाता इति प्रश्नः. घटाभावस्य अनुपलब्धिः हेतुः, अनुपलब्धेः पञ्चमी. अनुपलब्धिः गुणः तथापि स्त्रीलिङ्गे वर्तते. गुणः तु अस्ति, चिन्ता मास्तु, किन्तु स्त्रीलिङ्गे वर्तते. अतः विभाषागुणे स्त्रियाम् इति सूत्रेण धूमात् अनुपलब्धेः इत्यनयोः कथं पञ्चमी इति प्रश्नः. तर्हि तस्य अत्र समाधानमस्ति. समाधानस्य विषये बहु वक्तव्यं किञ्चित् नास्ति. अत्र शिष्टप्रयोगात् इति एकवारं वयं वक्तुं शक्नुमः. शिष्टानां प्रयोगे इत्युक्ते ये पण्डिताः भवन्ति, अस्माकं मुनयः भवन्ति, यदि तैः एतादृशः प्रयोगः कृतः चेत् चिन्ता मास्तु, तत् समीचीनमेव. आर्षप्रयोगः, शिष्टप्रयोगः इति वदामः. एतत् श्रुतं वा भवद्भिः? यथा भगवद्गीतामपि यतते इति पदम् आगच्छति. प्रायः व्याकरणशास्त्रानुगुणं तत् पदं समीचीनं नास्ति, तथापि शास्त्रे आगच्छति, शिष्टानां तादृशं प्रयोगं कृतं, समीचीनमेव इति पर्यायः अस्ति. सः एकः पर्यायः शिष्टानां प्रयोगे. अनन्तरं किं भवति? अत्र वैयाकरणैः सूत्रानुगुणमपि एतस्य समाधानं भवितुम् अर्हति इति किञ्चित् उक्तमस्ति. तर्हि अत्र एकवारं वदामि सुलभतया, अस्य बहु चर्चा न आवश्यकी. विभाषागुणे अस्त्रियाम् इति सूत्रमस्ति. तर्हि केचन किं वदन्ति, अत्र एतत् सूत्रम् एकं नास्ति, अत्र सूत्रद्वयमस्ति साक्षात् इति ते वदन्ति. विभाषा इति प्रथमं सूत्रं, गुणे अस्त्रियाम् इति प्रथमं सूत्रं. पूर्वस्मात् सूत्रात् पञ्चमी इत्यस्य अनुवृत्तिः भूत्वा विभाषा पञ्चमी इति प्रथमं. तदनन्तरं विभाषा गुणे अस्त्रियां पञ्चमी इति द्वितीयं. तर्हि यदि विभाषा पञ्चमी एतादृशः अत्र अर्थ यदि वयं स्वीकर्तुं शक्नुमः, तर्हि अत्र न कोऽपि दोषः इति किञ्चित् चर्चा अस्ति, काचित् चर्चा अस्ति. तस्य विषये यदि कश्चन प्रश्नः अस्ति चेत् चर्चयिष्यामः, नो चेत् अग्रे सरेम. प्रायः अत्र अस्माकम् अवगमनं किम् इत्युक्ते, एतद् मुख्यसूत्रं तस्य कुत्रचित् अपवादरूपेण एतादृशः प्रयोगः अपि दृश्यते. अत्र धूमः हेतुः अस्ति किन्तु गुणः नास्ति, तथापि अत्र पञ्चमी. अत्र अनुपलब्धिः गुणः अस्ति, हेतुः अपि अस्ति, स्त्रीलिङ्गमपि अस्ति, तथापि अत्र प्रयोगः. अनेन सूत्रेण तथा न उक्तं खलु इति प्रश्नः उदेति चेत् तस्य समाधानम् आर्षप्रयोगः शिष्टानाम् एतादृशः प्रयोगः कृतः अस्ति इति वक्तुं शक्नुमः. नो चेत् सूत्रानुगुणमपि समाधानं प्राप्तुं शक्नुमः इत्येव विषयः. स्पष्टं वा? किञ्चित् स्पष्टता जायते वा भ्रमः एव जायते? स्पष्टम्. अकर्तृ ऋणे इत्युक्ते किं महोदय? तस्य सूत्रस्य अस्माकं पठनं न अभवत्. किं जातम् अत्र 2323 इति किञ्चित् सूत्रमस्ति, हेतौ इति. पश्यन्ति वा अत्र? हेतौ इति सूत्रम्, एतत् सूत्रं. तस्मात् परं किञ्चित् सूत्रमस्ति, तस्मात् परं विभाषागुणे स्त्रियाम् इति सूत्रमस्ति. तर्हि अत्र अकर्तृर्यणे पञ्चम्याः इत्यस्य सूत्रस्य विषये किमपि न उक्तम्. अत्र केवलम् एतत् सूत्रम् उक्त्वा तस्मात् अनुवृत्तिः कथं भवितुम् अर्हति इत्येव उक्तमस्ति. अत्र साक्षात् सूत्रं किमस्ति, तस्य कः अर्थः,
तेन किं विहितमस्ति इति अष्टाध्यायं वयं द्रष्टुं शक्नुमः, किन्तु सः अत्र मुख्यविषयः नास्ति। स्पष्टं वा भवति? विद्यामहोदय स्पष्टं वा न वा? न किं न स्पष्टं? न अहम् अकर्तृयुरुणे इति पदस्य अर्थमेव ज्ञातुम् इष्टवती। ओहो हो हो। अत्र अस्मिन् सूत्रस्य विभागद्वयम् इति तत् अवगतवती कस्य सूत्रस्य विभाषागुणे? अत्र विभाषागुणे स्त्रियाम् इति सूत्रस्य विभागद्वयम् अस्ति इति तत् ज्ञातवती अहं। परन्तु तस्मात् अनन्तरं विभाषा इत्यत्र अकर्तृयुणे पञ्चमी इति सूत्रं पञ्चमी इति। अस्तु अस्तु, तर्हि एकवारं दर्शयामि। अत्र प्रथमं सूत्रमस्ति हेतौ, द्वितीयं सूत्रमस्ति अकर्तृर्यणो, एतावदेव खलु, अकर्तृर्यणे पञ्चम्याः इति अस्ति। द्वितीयं सूत्रं। तृतीयं सूत्रं किमस्ति? यदस्माभिः इदानीमेव पठितं, विभाषा गुणे स्त्रियाम् इति तृतीयं सूत्रं। स्पष्टं? तर्हि एतत् सूत्रं किं वदति? तृतीया विभक्तिः भवतु इति। एतद् अस्माभिः पठितं पूर्वमेव। इदानीम् अस्माभिः किं पठितं? विभाषा गुणे स्त्रियाम् इत्यस्य कार्यं किम् इति पठितम्। अस्य सूत्रस्य विषये अस्माभिः किञ्चिदपि न पठितं। स्पष्टं भवति? अस्य सूत्रस्य अत्र उल्लेखः जातः। अस्य सूत्रस्य अत्र विषयः कुत्र आगच्छति? अत्र विभाषा गुणे स्त्रियाम् इत्यस्य अवगमनावसरे केचन वैयाकरणाः किं वदन्ति इत्युक्ते, अत्र विभाषा गुणे स्त्रियाम् इति एकं सूत्रं नास्ति भोः। अत्र विभाषा गुणे स्त्रियाम् इति द्विधा विभजनं कर्तुं शक्नुमः। अत्र पञ्चम्याः इत्यस्मात् सूत्रात् विभाषा पञ्चमी इति वयं ग्रहीतुं शक्नुमः। पञ्चमी इति एकं सूत्रं भवतु, तदनन्तरं विभाषा पञ्चमी इत्यस्य अनुवृत्तिं भूत्वाम् इति द्वितीयं सूत्रं भवतु इति केषाञ्चित् वैयाकरणानां मतमस्ति इति तत्र दत्तमस्ति। एतस्य आवश्यकता कुत्र इत्युक्ते, यदि एतादृशं विभजनं कुर्मः चेत् विभाषा पञ्चमी इति किं वदति? पञ्चमी हेतुः यत्र अस्ति तत्र गुणः भवतु वा न वा, पञ्चमी भवितुम् अर्हति एव इति उक्तं। तस्मात् कारणात् किं भवति? धूमवान् पर्वतः वह्निमान् धूमात्, अत्र धूमः अस्ति, धूमः हेतुः अस्ति, गुणः भवति वा न वा, चिन्ता मास्तु, विभाषा पञ्चमी इति कश्चन विचारः, तदेव उक्तं। साक्षात् अस्य सूत्रस्य अर्थः कः इति अस्माभिः न पठितम्। यदि तस्य विषये भवत्याः किं वदामः, ज्ञातुम् इच्छा अस्ति चेत् अष्टाध्यायं पश्यन्तु एकवारं। स्पष्टं वा? अस्तु अस्तु महोदय, आम्, समाधानं प्राप्तम्। अस्तु, तर्हि सरेम अग्रे। आम् महोदय। हा, तर्हि अत्र विद्यामहोदय एव पठतु अग्रे, कृष्णाद् विना। कृष्णात् विना नान्या गतिः, कृष्णं कृष्णेन विना नान्या गतिः, पृथक् विना नानाभिस्तृतीयान् अन्यतरस्याम्। पृथक् विना नाना इत्येतैः योगे तृतीया स्यात्, पञ्चमी द्वितीये च। कृष्णात् विना नान्या गतिः, अत्र विना इति कृष्णेन अन्वितः, अतः कृष्णात् पञ्चमी। पञ्चम्याः अभावे अनेनैव सूत्रेण द्वितीया तृतीया च भवतः। कृष्णाद् विना
नान्या गतिः कृष्णं वर्जयित्वा अन्या गतिः नास्ति इत्यर्थः कृष्णात् पृथक् नान्या गतिः कृष्णात् नाना नान्या गतिः अयं विषयः अस्माभिः पूर्वमेव दृष्टः तृतीया विभक्ति विषयस्य पठनावसरे तदेव सूत्रम् अत्रापि आगच्छति पञ्चमे विभक्ति प्रकरणे अध्याये किं वदति पृथक् विना नाना एतेषां पदानां प्रयोगः यत्र दृश्यते तत्र न केवलं तृतीया अन्यासां विभक्तीनामपि प्रयोगः भवितुम् अर्हति इत्येव तर्हि उदाहरणं किम् अन्या गतिः इत्युक्ते something separate different प्रयोजनं कृष्णः भगवान् कृष्णः गतिः नास्ति किं नास्ति गतिः नास्ति गतिः कृष्णात् नास्ति विना गतिः नास्ति सत्यम् अन्या गतिः नास्ति तन्विना कृष्णं वर्जयित्वा अन्या गतिः नास्ति इत्यर्थः तर्हि एतदर्थं सूचनाय पर्यायाः सन्ति के ते पर्यायाः इत्युक्ते कृष्णाद् विना नान्या गतिः इति पञ्चम्यन्तं भवितुम् अर्हति कृष्णेन विना नान्या गतिः भवितुम् अर्हति तथैव कृष्णं विना नान्या गतिः इत्यपि भवितुम् अर्हति न तत्र दोषः तथैव विना इत्यस्य स्थाने पृथक् नाना इत्यनयोः अपि प्रयोगः भवितुम् अर्हति इत्येव विषयः अत्र तु कश्चन क्लेशः नास्ति खलु स्पष्टं वा नाना अपि पृथक् वा विना इति पदस्य भिन्नः पर्यायपदमेव वा भिन्न इत्युक्ते नाना इत्यस्य अर्थः प्रायः भिन्नः कृष्णात् भिन्नः भिन्ना अन्या गतिः नास्ति इत्यर्थः समानमेव अर्थः सूक्ष्मभेदः अस्ति खलु पृथक् इत्युक्ते किं सेपरेट् विना इत्युक्ते किं विदौट् वर्जयित्वा नाना इत्युक्ते किं डिफरेंट भिन्न there is nothing separate without Krishna there is nothing without Krishna there is nothing separate from Krishna there is nothing different from Krishna स्पष्टम् तर्हि अग्रे शैलजा पेम्माराजु महोदय अस्ति वा आं महोदय पठतु कृपया ग्रामात् दूरं नगरं गृहात् अन्तिकं गोष्ठं ग्रामस्य दूरं नगरं गृहस्य अन्तिकं गोष्ठं दूरान्तिकार्तैः षष्ट्यन्तरस्याम् एतैः योगे षष्ठी स्यात् पञ्चमी च दूरान्तिकार्तैः इति कथनात् दूरार्थकानाम् अन्तिकार्थकानां पर्याय one second महोदय पर्यायानामपि न तस्य किञ्चित् त्रुटनम् आवश्यकम् क्षम्यताम् दूरान्तिकार्तैः इति कथनात् दूरार्थकानाम् अन्तिकार्थकानां पर्यायाणाम् अपि ग्रहणम् अतो दूरान्तिकार्तैः शब्दैः सह योगे षष्ठी भवति पञ्चमी च ग्रामात् दूरं नगरम् अत्र दूरेण योगे ग्रामस्य अतो ग्रामात् पञ्चमी प्रकृतसूत्रेण गृहात् अन्तिकं गोष्ठम् अत्र अन्तिकेन योगे गृहस्य अतो गृहात् पञ्चमी प्रकृतसूत्रेण पर्यायाणामपि ग्रहणात् ग्रामात् विप्रकृष्टं नगरं गृहात् निकटं गोष्ठं
इत्यत्रापि पञ्चमी भवति। पञ्चम्याः अभावे अनेनैव सूत्रेण षष्ठी भवति। यथा ग्रामस्य दूरं नगरं, गृहस्य अन्तिकं गोष्ठम्। उत्तमम् उत्तमम् उत्तमं पठनम्। इत्यस्य विषये अपि प्रायः क्लेशकरः नास्ति किञ्चिदपि। उदाहरणद्वयं खलु तत्र आरम्भे। ग्रामात् दूरं नगरं, गृहात् अन्तिकं गोष्ठम्। गोष्ठम् इत्यस्य कः अर्थः जानाति वा? Tabela. तबेला इति वा? Where the cows reside. गोगोष्ठं। गोशाला, गोगोष्ठं तावदेव। गोष्ठ, a board of cattle, cow house. अन्तिकम् इत्युक्ते किं महोदय? मध्ये, Inside. मध्ये, inside. मध्ये कथम् आसीत् गोष्ठं? तावदेव खलु। अस्माकं भारतदेशे गृहस्य द्वारमस्ति। तद्द्वारम् उद्घाट्य मध्ये गच्छामः चेत् आरम्भे कोर्ट्यार्ड् अस्ति। कोर्ट्यार्ड् अस्ति, तस्य एकस्मिन् भागे गोष्ठमस्ति, अपरस्मिन् भागे कूपिः अस्ति, क्षम्यतां वेल् अस्ति, तत्सर्वमस्ति खलु, कूपः मम अस्ति। गृहे अपि एवमेव अस्ति भारते। ममापि आमामां ग्रामे मम गृहे अपि एतादृशमेव अस्ति। आम्। तत् हैजेनिक् अस्ति वा न वा इति आधुनिकाः प्रष्टुं शक्नुवन्ति। So you had cows? Yes, cows, Wow. bulls, horses, everything. Very nice. have one. My childhood was well. Now my uncles look after it, but my childhood was all summer holidays at least was in those places. So it's good. You can have butter with roti and so much milk and right. It's we used to be there excellent. at the source of when milking was happening. Sometimes again we could question its hygiene and all that, but we used to even drink the freshly milk also. And I used to milk freshly also. milked cow milk is very healthy. Actually. Directly also. I don't know. Yeah. Anyway. कार्यमपि अहं कृतवती किं? तेषां स्नानं सर्वम्। उत्तमम्। How about picking up cow dung? चरणं, You did? गोश्चरणं। Cow dung, and then we make those cow dung cakes. Cow dung cakes. Right, and then spread, using it on the walls and on the floors, everything. What is it called in Sanskrit? The Nasmarami Danim. You mean the cow dung cake, whatever, right? The one you put it on the wall for drying and then becomes fuel? Yes. Yeah. So I don't, we look up, need to look up. What in Marathi? Marathi, Gauri. Gauri. Tamil Varatti. Gauri, not Gauri, Gauri. Gauri, I see. Gauri. Shenacha Gauri. Shena was for cow dung. Gauri was that actual thing, circular thing. Yeah. What do you call in Tamil? No, they. Tamil? Someone Varatti. Varatti. Okay. Telugu? Telugu, it's called Pidaka. Pidaka. Interesting. In Hindi, it is gobar. Gobar. Well, gobar is the material. It's a raw thing. Yeah, raw. Not the dried. Right. What you make out of that is probably different. Gobar ke what? Malayalam? JK Mode? On spot. I don't know what the Tamil, it is Varatti. It's close to Varatti. No, Varatti is something different. So the gobar equivalent is Chanagam, which is Chani Tamil. Okay, that's cow dung, yeah. Did we lose any subject? Representation? Punjabi. Well, over here. Maybe more than maybe. I don't know. I know more Gujarati than Punjabi, actually. Okay. I was raised in Gujarat, so. Good. तर्हि गृहस्य अन्तिकं गोष्ठम्
इति उदाहरणमस्ति अत्र। गृहात् अन्तिकं गोष्ठं, गृहस्य अन्तिकं गोष्ठम् उदाहरणद्वयमत्र प्रत्येकस्य विषये अनेन सूत्रेण भवितुम् अर्हति। अन्यत्तरस्याम् इत्युक्ते विभाषा षष्ठी भवितुम् अर्हति। कुत्रचित् विभाषा उक्तं, कुत्रचित् अन्यत्तरस्यां किमर्थं महर्षि पाणिनि तथा उक्तवान् इत्यस्य विषये प्रायः द्रष्टव्यं, किन्तु अन्यत्तरस्याम् इत्युक्ते विकल्पेन एव। दूरान्तिकार्थैः योगे षष्ठी अन्यत्तरस्याम् इति चिन्तयन्तु। एतैः योगे न केवलं दूरः अन्तिकः, दूरम् अन्तिकम् अनयोः शब्दयोः एताभ्यां शब्दाभ्यां योगे अर्थकाः समानार्थकाः अन्येपि शब्दाः सन्ति चेत् तैः योगे अपि षष्ठी स्यात्, पञ्चमी च इति उक्तम्। पञ्चमी भवितुम् अर्हति, षष्ठी च। दूरान्तिकार्थैः इति कथनात् दूरार्थकानाम् अन्तिकार्थकानां पर्यायाणाम् अपि ग्रहणम् इति अर्थः। ग्रहणं कन्सिडरेशन्, केषां ग्रहणं पर्यायाणाम् अपि, केषां पर्यायाणाम् अन्तिकार्थकानां दूरार्थकानाम्। उदाहरणं किं दूरार्थकस्य पर्यायपदं? विप्रकृष्टम् इति समानार्थकशब्दः प्रायः दूरार्थकः। निकटं समीपं, मध्ये, न निकटं समीपं, समीपार्थे। तर्हि दूरम् इत्यनेन न केवलं दूरं, समीपार्थस्यपि अत्र ग्रहणं दर्शितमस्ति। निकटम् इत्युक्ते समीपम् इति मम चिन्तनं। मम निकटे पुस्तकं नास्ति तादृश। क्लोस् बाय, नियर्, तादृशमस्ति अर्थः। निकटम् अत्र नास्ति, दत्तं नास्ति। अस्तु, तर्हि प्रायः अर्थबोधः जातः खलु महोदय? पर्यायाणां पर्यायार्थकः सत्यं। पर्यायः पर्यायाणां, रामः रामाणाम्। अस्तु, अर्थकः पर्यायः? पर्याय इस् अल्टर्नेटिव्। Synonym. Alternative. No. Actual closest translation is alternative. Synonym is alternative word. But paryaya is more generic. You could use it in other cases also, not just only for word. Paryaya is alternative. स्पष्टं? पर्यायाणाम् अपि ग्रहणम्, अतः दूरान्तिकार्थैः शब्दैः सह योगे षष्ठी भवति, पञ्चमी च। उदाहरणं ग्रामात् दूरं नगरम्। अत्र दूरेण योगः कस्य? ग्रामस्य इति अस्ति। नगरम् अपि वक्तुं शक्नुमः, किन्तु अत्र दूरेण योगः ग्रामस्य is closely associated with grama first, then comes nagaram. दूरं पदं योगः ग्रामस्य, अतः ग्रामात् पञ्चमी प्रकृतसूत्रेण, न तु नगरात्। कस्य पञ्चमी इत्यपि अस्माभिः चिन्तनीयं खलु। ग्रामात् दूरं नगरम् अथवा ग्रामः दूरं नगरात्, अर्थभेदः जायते खलु। यत्र दूरेण योगः, दूरं पदस्य योगः ग्रामेण सह, अतः ग्रामात् पञ्चमी प्रकृतसूत्रेण। प्रकृतसूत्रेण इत्युक्ते अनेन सूत्रेण, यस्य पठनम् इदानीं भवति, तेन सूत्रेण। गृहात् अन्तिकं गोष्ठम्, अत्र अन्तिकेन योगः गृहस्य, अतः गृहात् पञ्चमी प्रकृतसूत्रेण। पर्यायाणामपि ग्रहणात् उदाहरणानि अपि दत्तानि। ग्रामात् विप्रकृष्टं नगरं, दूरम् एव समानार्थकः, निकटम् इत्यत्रापि पञ्चमी भवति। पञ्चम्याः अभावे अनेनैव सूत्रेण षष्ठी भवति। ग्रामस्य दूरं नगरं, गृहस्य अन्तिकं गोष्ठम्, अत्र न कोऽपि दोषः। एते पर्यायाः। स्पष्टम्? सरेम अग्रे? तर्हि स्मिता महोदय अस्ति वा? अस्मि महोदय। पठतु कृपया अग्रिमम्। ग्रामस्य दूरात् विप्रकृष्टात् वनमस्ति। वृक्षस्य अन्तिकात् निकटात् गौः अस्ति। दूरान्तिकार्थेभ्यो द्वितीया।
दूरान्तिकार्थेभ्यः शब्देभ्यः द्वितीया स्यात् पञ्चमी तृतीयापि। दूरान्तिकार्थेभ्यः इति कथनात् दूरार्थकानाम् अन्तिकार्थकानां पर्यायाणामपि ग्रहणम्। अयमत्र विशेषः। पूर्वसूत्रेण दूरान्तिकार्थैः योगे तदर्थान्वितात् पञ्चमी षष्ठी च विभक्तिः विहिता। अनेन सूत्रेण तु दूरान्तिकार्थेभ्यः शब्देभ्यः एव विभक्तयः विहिताः। विभक्तीनामर्थेऽपि प्रातिपदिकार्थः एव। सप्तम्यधिकरणे च इति सूत्रेणापि दूरान्तिकार्थेभ्यः सप्तमी विहिता। प्रकृतसूत्रेण तु द्वितीया पञ्चमी तृतीया चेति तिस्रो विभक्तयः विहिताः। अग्रे पठामि वा महोदय? अन्तिमम्। एवञ्च चतस्रः विभक्तयः भवन्ति। यथा ग्रामस्य दूरं वनम् अस्ति, ग्रामस्य दूरेण वनम् अस्ति, ग्रामस्य दूरात् वनम् अस्ति, ग्रामस्य दूरे वनम् अस्ति। वृक्षस्य अन्तिकं गौः अस्ति, वृक्षस्य अन्तिकेन गौः अस्ति, वृक्षस्य अन्तिकात् गौः अस्ति, वृक्षस्य अन्तिके गौः अस्ति। अत्र पूर्वोक्तेषु आद्येषु चतुर्षु वाक्येषु ग्रामस्य इति, अवशिष्टेषु चतुर्षु वाक्येषु वृक्षस्य इति च श्रूयते। तत्र ग्रामात् इति वृक्षात् इत्यपि प्रयोक्तुं शक्यते। दूरान्तिकार्थैः षष्ट्यन्यतरस्याम् इति सूत्रबलात्। एवं च पुनः अष्टौ वाक्यानि सम्भवन्ति इति फलितम्। इदमत्र विज्ञेयम्। दूरः पन्ताः निकटो ग्रामः इत्यादौ दूरशब्दः निकटशब्दश्च सत्त्ववाचिनौ अर्थात् द्रव्यवाचिनौ। असत्त्ववचने एव पूर्वोक्ताः चतस्रः विभक्तयः। सत्त्ववचने तु विशेष्यानुसारेण विभक्तयः भवन्ति। यथा दूरः पन्ताः, दूराय पथे, दूरस्य पथः इत्यादि। सत्वं नाम लिङ्गसंख्यान्वयी। उत्तमं पठनं। तर्हि अत्रापि प्रायः क्लेशकरविषयः नास्ति, किन्तु बहवः अंशाः सन्ति। क्षम्यताम्, अत्र टेक्स्ट् भवति मम लेप्टाप् मध्ये, तत्र तस्य निष्कासनं कथं करोमि न जानामि। तर्हि अत्र पूर्वतनसूत्रेण किम् उक्तमस्ति? दूरान्तिकार्थैः षष्ठी अन्यतरस्यां। कदा भवति? दूरान्तिकार्थैः इत्युक्ते दूरः अन्तिकः इत्यनकर्थानां पर्यायीशब्दानां च तेषां तथैव पर्यायाणामपि योगे तस्य पदस्य अन्वयः यत्र भवति येन पदेन सह तस्य पदस्य पञ्चमी। पुनरेकवारं दर्शयामि। अत्र ग्रामात् दूरं नगरम्। अत्र दूरम् इति शब्दः अस्ति। एतत् पदं केन सह अन्वेति? ग्रामः इत्यनेन सह। तर्हि ग्रामात् इत्यस्य पञ्चमी। स्पष्टं? दूरं भवतु, अन्तिकं भवतु, समानार्थकानि अन्यानि पदानि अपि भवन्तु, विप्रकृष्टं, निकटम् इत्यादीनि। तर्हि तैः योगे पञ्चमी भवति। एतेषां पदानां पञ्चमी भवति वा? न। अनेन सूत्रेण दूरम् इत्यस्य पञ्चमी भवति वा? न भवति। एतत् सूत्रं किं वदति? यत्र दूरम् इति पदं दृश्यते तत्र अनेन पदेन एतत् पदं केन सह अन्वेति? तस्य पञ्चमी। दूरम् इति पदं ग्रामः इत्यनेन अन्वेति इत्युक्ते सम्बन्धं प्राप्नोति। तर्हि ग्रामः इत्यस्य पञ्चमी, न तु दूरं पदस्य। इति स्पष्टं? स्पष्टं वा? अत्र दूरान्तिकार्थैः पञ्चमी विभक्तिः अस्ति सूत्रे।
सूत्रे यदि यत्र पञ्चमी भवति तत्र योगे इति स्थापयितुं शक्नुमः। दूरान्तिकार्तैः पदैः योगे षष्ठी भवतु इति अर्थः सूत्रस्य, न तु दूरं पदस्य अथवा अन्तिकं पदस्य। एतत् स्पष्टं वा न वा? कश्चन वदतु, प्रायः म्यूट् मध्ये भवन्ति सर्वे। आम् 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 महोदय। अस्तु, तर्हि अत्र अग्रिमं सूत्रं दूरान्तिकार्थ्यभ्यः, अत्र दूरान्तिकार्थैः इति नास्ति, दूरान्तिकार्थ्यभ्यः द्वितीया इत्युक्ते दूरान्तिकार्थ्यभ्यः शब्देभ्यः द्वितीया, एतेभ्यः शब्देभ्यः एव द्वितीया भवतु इति। उदाहरणार्थम् अत्रैव अस्ति, ग्रामस्य दूरं वनमस्ति, ग्रामस्य दूरेण वनमस्ति, ग्रामस्य दूरात् वनमस्ति, ग्रामस्य दूरे वनमस्ति। अत्र कति पर्यायाः? चत्वारः। चत्वारः पर्यायाः, पुल्लिङ्गपदं, चत्वारः पर्यायाः। दूरं, दूरेण, दूरात्, दूरे। एताः विभक्तयः कस्य पदस्य? दूर इति प्रातिपदिकं यदि चिन्तयामः तर्हि तस्य दूरपदस्य एताः विभक्तयः खलु, न तु ग्रामपदस्य। भेदः दृश्यते वा स्पष्टतया? दूरं, दूरेण, दूरात्, दूरे एतादृशरूपाणि कस्य? दूरपदस्य। अनेन सूत्रेण दूरान्तिकार्तेभ्यः द्वितीया, दूरान्तिकार्तेभ्यः शब्देभ्यः द्वितीया स्यात्, पञ्चमी स्यात्, तृतीयापि स्यात् इति अनेन सूत्रेण अनुवृत्तिसहितसूत्रं यदि द्रक्ष्यामः तर्हि तत्सर्वं स्पष्टं जायते। तत्र अन्यमपि अस्ति, अग्रे सूत्रम् आगच्छति सप्तम्यधिकरणे, अनेन सूत्रेण सप्तमी अपि भवतु इति वदति तत् सूत्रं। तर्हि प्रायः अत्र एवञ्च चतस्रः विभक्तयः भवन्ति इति उक्तम्। अत्र स्पष्टं? भेदः स्पष्टः वा? आम्, अस्तु। तस्यैव अन्तिकपदस्यापि अत्र समानानि उदाहरणानि, अन्तिके, अन्तिकेन, अन्तिकात्, अन्तिके एतादृशरूपाणि भवितुम् अर्हन्ति। अत्र तर्हि अत्र सर्वत्र ग्रामस्य वृक्षस्य इति दत्तमस्ति। एतानि चत्वारि उदाहरणानि यदि द्रक्ष्यामः, पश्यामः चेत् तत्र सर्वेषु उदाहरणेषु यद्यपि दूरपदस्य चतस्रः विभक्तयः अत्र सन्ति, ग्रामपदस्य तु केवलं ग्रामस्य तदेव अस्ति रूपं सर्वत्र खलु। वनं पदस्य अपि अत्र समानं। वनम् इत्यस्य विषये तु किञ्चित् नास्ति। अस्माकं लक्ष्यं कुत्र अस्ति? दूरं ग्रामस्य इत्यत्र। पूर्वं सूत्रं किं वदति? ग्रामस्य इत्यस्य स्थाने ग्रामात् इत्यपि भवितुम् अर्हति। स्पष्टम्? अत्र पश्यन्तु, ग्रामात्, ग्रामस्य दूरं, ग्रामात् दूरम् इति रूपद्वयम् अनेन सूत्रेण। एतत् सूत्रं दूरान्तिकार्तेभ्यः द्वितीया इति किं वदति? दूरम् इत्यस्य स्थाने दूरेण, दूरात् इति भवितुम् अर्हति। तदनन्तरम् एकं सूत्रमस्ति, तत्र दूरे अपि भवितुम् अर्हति इति वदति। तर्हि दूरपदस्य चत्वारि रूपाणि भवितुम् अर्हन्ति अनेन सूत्रेण। तथैव अन्यत् एकं सूत्रमस्ति तेन सूत्रेण। एतेन सूत्रेण किं? ग्रामात् ग्रामस्य इति पर्यायद्वयम्। आहत्य पर्यायाः कति भवन्ति? सिम्पल् मैथ्। चतस्रः। न, चत्वारः पर्यायाः दूरपदस्य, दूरमित्यस्य ग्रामात् इति गृहीत्वा, ग्रामस्य इति गृहीत्वा अन्ये चत्वारः पर्यायाः, अष्टपर्यायाः तावदेव। तदेव विषयः अत्र उक्तः। अत्र पूर्वोक्तेषु आद्येषु चतुर्षु वाक्येषु ग्रामस्य इति, अत्र अवशिष्टेषु चतुर्षु वाक्येषु वृक्षस्य इति च श्रूयते। तत्र ग्रामात् इति, वृक्षात् इति अपि प्रयोक्तुं शक्यते। ग्रामस्य स्थाने ग्रामात् अपि प्रयोक्तुं शक्यते। तर्हि केन सूत्रेण? षष्ठन्यत्तरस्यां दूरान्तिकार्तैः, यथा पूर्वम् अस्माभिः पठितम् अत्र इदानीमेव। एवञ्च पुनः अष्टौ वाक्यानि सम्भवन्ति इति फलितम्। तावदेव। तर्हि काम्बिनेशन्स्, पर्म्युटेशन्स्, काम्बिनेशन्स् 8। स्पष्टं? स्पष्टं वा? आं महोदय। अस्तु। तर्हि अन्तिमः विषयः किमस्ति? अत्र कुतश्चित् अन्यत्र, कुत्रचित् अन्यत्र दूरः पन्थाः, पन्थः इत्युक्ते मार्गः, पन्थः इति पुल्लिङ्गः, प्रथमा विभक्ति, एकवचन,
पदं खलु पन्थाः दूरः पन्थाः निकटः ग्रामः इति रूपं यदि दृश्यते चेत् तत्र किञ्चित् भिन्नमस्ति अत्र दूरः निकटः एते पदे विशेषणे स्तः गुणः नास्ति अत्र पन्तः इत्यस्य एव विशेषणम् अस्ति दूरः ग्रामः निकटः इत्यादौ दूरशब्दः निकटशब्दः च अत्र किञ्चित् परिभाषाशब्दाः अत्र प्रयुक्ताः सन्ति टेक्निकल् टर्म्स् आर् यूस्ड् सत्त्ववाचिनो द्रव्यवाचिनो किन्तु इति वयं जानीमः विशेषणविशेष्यभावः यल्लिङ्गं यद्वचनं याच विभक्तिः विशेषणस्य तल्लिङ्गं तद्वचनं तास विभक्तिः विशेषस्यापि इति खलु तर्हि लिङ्गसङ्ख्यान्वयी विशेषणं सो दिस् इस् जस्ट् टिप्पणी इस् अ फुट् नोट् हियर् यत्र कुत्र दूरः पन्तः निकटः ग्रामः इति दृश्यते तत्र तस्य पदस्य विभक्तिः विशेष्यानुगुणं चलति इत्येव स्पष्टम् अस्तु तर्हि अत्र अन्तिमः अंशः अस्ति गुरुमहोदय पठतु कृपया तदनन्तरं समापयामः कर्म प्रवचनीय पंचमी आ हिमालयात् चीना देशः आ तेन विना आ हिमालयात् भारतदेशः आ तेन सह पंचम्यपाङ्गपरिभिः अप आङ्गपरि इत्येतैः कर्मप्रवचनीयैः योगे पंचमी स्यात् मर्यादा अभिविविधश्चेति द्वौ अर्थौ आङ्गः तादृशार्थकेन आङ्गः योगे पंचमी भवति मर्यादा नाम तेन विना अभिविधिर्नाम तेन सह आ हिमालयात् चीनादेशः हिमालयं वर्जयित्वा ततः चीनादेशः आ हिमालयात् भारतदेशः हिमालयम् अभिव्याप्य भारतदेशः अपहरेः संसारः परिहरेः संसारः हरिं वर्जयित्वा संसारः इत्यर्थः तर्हि अत्र पूर्वम् एकवारम् अहं प्रायः स्मारितवान् कर्मप्रवचनीय इत्यपि एकः प्रकारः अस्ति उपभेदः इति वक्तुं शक्नुमः उपपदविभक्तेः एव कर्मप्रवचनीय इत्युक्ते कानिचन पदानि सन्ति बहूनि न सन्ति केवलम् उपदशपदानि आ अप परि इत्यादयः तेषाम् आवलिः अपि द्रष्टुं शक्नुमः तैः पदैः सह तेषां पदानां यत्र प्रयोगः दृश्यते तत्रापि केचन नियमाः तत्र कर्मप्रवचनीय इति उपभेदः वक्तुं शक्नुमः तदनन्तरं कर्मप्रवचनीय अपि उपपदविभक्तेः एव तत्रैव परिगणना भवतु इत्यपि उक्तमस्ति उदाहरणं द्रक्ष्यामः तेन सुलभता भवति अत्र सूत्रे किम् उक्तमस्ति पञ्चमी अप आङ् परिभिः एतैः त्रिभिः योगे पञ्चमी भवतु इति सूत्रस्य साक्षात् अर्थः अत्र सन्धिविच्छेदं चिन्तयितुं शक्नुवन्ति वा सर्वे पञ्चमी अप आङ् परिभिः पञ्चमी अप पञ्चम्यप अप आङ् पञ्चम्यपाङ्ग परिभिः इति स्पष्टं वा यदि सन्धिविच्छेदं कृत्वा द्रक्ष्यामः चेत् तर्हि अत्र पदद्वयं प्रथमं पदं पञ्चमी द्वितीयपदम् अपाङ्गपरिभिः इति बहुवचनान्तं पदं तत्रापि समासेन त्रीणि पदानि तत्र अप आङ् परि तैः अप आङ् परिभिः अपाङ्गपरिभिः पञ्चमी तर्हि अप आङ् परि इत्येतैः कर्मप्रवचनीयैः योगे पञ्चमी स्यात् इति सूत्रस्य अर्थः तर्हि आङ् इत्यस्य कः अर्थः इत्युक्ते आङ् इत्यस्य द्विविधः अर्थः अस्ति एकः अस्ति मर्यादा अभिविधिश्च इति द्वौ अर्थौ आङ्गः आङ्गः इत्युक्ते आङ्गपदस्य षष्ठीविभक्तिः आङ्गपदस्य आङ्गः द्वौ अर्थौ कौ त्वौ द्वौ अर्थौ इत्युक्ते प्रथमः अर्थः मर्यादा द्वितीयः अर्थः अभिविधिः मर्यादा इत्युक्ते किं लिमिट् अस्ति अभिविधिः इत्युक्ते तेन सह इति सुलभतया
अवगन्तुं शक्नुमः। मर्यादा नाम तेन विना, अभिविधिः नाम तेन सह। तर्हि अत्र प्रसिद्धम् उदाहरणम् अस्ति अत्र। हिमालयात् चीनादेशः इति कोऽपि वदति चेत् तस्य अर्थः कः? हिमालयं वर्जयित्वा चीनादेशः। चीनादेशे हिमालयप्रान्तः नास्ति इति तस्य अर्थः। तस्यैव पदस्य उपयोगेन एतद् वाक्यं भवितुम् अर्हति। हिमालयात् भारतदेशः इति कश्चन वदति चेत् तत्र इत्यस्य अर्थः भिन्नः। हिमालयम् अभिव्याप्य, हिमालयं गृहीत्वा, भारतदेशे एव हिमालयः अस्ति इति अर्थः। Mahoday, very confusing. So the term is used in both ways. Depending on context, you make the meaning out of it. So how would a reader know whether it is with or without? If you are an Indian, you will take this meaning. Then you say India includes Himalaya, but if it is you're talking about China, you don't include Himalaya. Correct. But it's the same word, right? Same word, same word. Interesting. Interesting. द्वौ अर्थौ विरुद्धार्थौ। Absolutely. अभिविधि आम् भवति तथा। तर्हि एतत् स्पष्टं। तर्हि अत्र किं भवति? इत्यस्य पदस्य उपयोगम् अत्र भवति। कर्मप्रवचनीयशब्दः अयं, तस्य तेन योगे हिमालयः इत्यस्य हिमालयात् भवति इत्येव अस्माकं लक्ष्यं। तथैव अन्यानि पदानि सन्ति खलु। आङ्, अपहरेः संसारः, परिहरेः संसारः, एतानि उदाहरणानि, एते उदाहरणे अत्र। तस्य कः अर्थः? हरिं वर्जयित्वा संसारः इत्यर्थः। अत्र स्पेस् अस्ति मध्ये। अपहरेः संसारः, परिहरेः संसारः। Actually, in language there is no space, but it's mentioned here for clarity, just like Himalayat. If this is written with no space, then also there is no mistake. But from a technical perspective, if you parse the sentence, these are different terms. Himalayat Chinadeshah. तत्र इत्यनेन योगे हिमालयस्य पंचमी अनेन सूत्रेण। स्पष्टं वा? अस्तु। तर्हि अत्र स्थगयामः। एतेन पञ्चमी विभक्तिप्रकरणस्य समाप्तिः। तदनन्तरम् अध्यायद्वयमेव अवशिष्टं। षष्ठी विभक्तिः, सप्तमी च, तेषाम् अग्रे पठनं कुर्मः। षष्ठी विभक्तिः प्रायः कारकविभक्तिः नास्ति इति अस्माभिः उक्तमस्ति। तर्हि तत्रापि सूक्ष्मभेदाः सन्ति। कारकविभक्तिः अपि अस्ति कुत्रचित्, कुत्र भवति कुत्र न इत्यस्य विषये। षष्ठीविभक्तेः विषये किञ्चित् सूक्ष्मतया पठितव्यम् अस्माभिः। बहु किञ्चित् वक्तव्यम् अस्ति तत्र। दिस् चाप्टर् इस् नाट् वेरि स्माल्, बट् इट्स् नाट् दट् काम्प्लिकेटेड् आल्सो। अन्तिमं सप्तमी विभक्तिः लघुपाठः, देर् आर् 3 pages। तत्र समापयित्वा पुनरेकवारं सर्वेषाम् अंशानाम् अवलोकनं कुर्मः। So I have multiple objectives in taking Karaka Vibhakti. One is obviously Karaka Vibhakti विषयस्य परिचयः, तथैव एतेषां ग्रन्थानां पठनं कथं भवितुम् अर्हति। पारिभाषिकशब्दाः आगच्छन्ति बहुत्र। तर्हि comfort to start reading books like this, where there is a lot of technical terminology, language is slightly different than the normal भाषा प्रवेशे। कथा सन्ति, तादृशं नास्ति, तादृशी भाषा नास्ति। So an exposure to that. Then once you get a little comfortable with this, then ashtadhyayi.com, there you can look at the commentary. You can relate to what is said in like Kashika Vrittihi, Siddhanta Kaumudi. For your research, this will be a helpful tool. How do you get familiar with this kind of language and start interpreting it? So that's also an objective of studying this. Satyam, so many new words in this book. And like you said, classical words in Sanskrit, but so yeah, I think just if you can keep it in your mind, it's even if you don't memorize those words, the style of this kind of writing, right? If you study any other grammar books, then the style is quite different. Everywhere they will use this Panchami Vibhakti, right? And the Panchami will suddenly mean something different. Panchami is used as an argument, for example, right? So to get used to the style of this kind of writing was also one of my objectives. So after we finish this in probably 2 or 3 classes, then we can step back and see where we all are collectively and what would be in the best interest of all of us going forward. If you have some ideas, obviously start thinking. Astu. स्थगयामः तर्हि।
अन्तिमं प्रार्थनां करोतु कृपया शैलजा महोदय। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ हरि ओम सर्वेभ्यः धन्यवादाः। पुनर्मिलामः। हरि ओम, धन्यवाद। धन्यवादः धन्यवाद। महोदय। धन्यवादः।